चतुर्थस्कन्धः अथ सप्तमोऽध्यायः। मैत्रेय उवाच इत्यजेनानुनीतेन भवेन परितुष्यता अभ्यदायि महाबाहो प्रहस्य श्रूयतामिति। श्रीमहादेव उवाच नागं प्रजेशबालानां वर्णयेनानुचिन्तये देवमायाभिभूतानां दण्डस्तत्र धृतो मया प्रजापतेर्दग्धशीर्ष्णो भवतु अजमुखं शिरः मित्रस्य चक्षुष ईक्षेत भागं स्वं बर्हिषो भगः पूषा तु यजमानस्य दद्भिर्जक्षतु पिष्टभुक् देवा प्रकृतसर्वाङ्गा येम उच्छेषणं ददुः बाहुभ्यामश्विनो पुष्णो हस्ताभ्यां कृतबाहवः भवन्तु अध्वर्यवश्चान्ये वस्तश्पश्रुः भृगुर्भवेत्। मैत्रेय उवाच तदा सर्वाणि भूतानि श्रुत्वा मीदुष्टमोदितं परितुष्टात्मभिः तात साधु साद्वित्यथा ब्रुवन् ततो मीड्वांसं मामन्त्र्य शुनासीरा सहर्षिभिः भूयः तद्देव यजनं समीड्वद्वेदसो ययुः विदायकाश्रेण तत् यदा भगवान् भवः सन्ददुःखस्य कायेन सवनीयपशोषिरः सन्धीयमाने शिरसि दक्षो रुद्राभिवीक्षितः सदः सुप्त इवोतस्थौ ददृशे च अग्रतो मृडम् तदा वृषध्वजद्वेष कलिलात्मा प्रजापतिः शिवावलोकादभवत् शरद्रथ इवामलः भवस्तवाय कृतधीः नाशक्नोत् अनुरागतः औत्कण्ठ्याद् बाष्पकलया सम्परेतां सुतां स्मरन् कृच्छ्रात् संस्तभ्य च मनः प्रेम विक्वलितः सुधीः शशंस निर्व्यलीकेन भावेन ईशं प्रजापतिः दक्ष उवाच भूयान् अनुग्रह अहो भवता कृतो मे दण्डस्त्वया मयि भृतो यदपि प्रलब्धः न ब्रह्मबन्धुषजवा भगवन्नवज्ञा तुभ्यं हरेश्च कुत एव धृतव्रतेषु विद्यातपोव्रतधरानुकतस्म विप्रान् ब्रह्मात्मतत्त्वम् अवितुं प्रथमं त्वमस्राक तद्ब्राह्मणान् परमसर्वविपत्सुपासि पालः पशूनिव विभो प्रगृहीतदण्डः योऽसौ मया विदत तत्त्वदृशा सभायां क्षिप्तो दुरुक्तिविशिखैः अगनय्य तन्माम् अर्वाक्पतन्तमर्हत्तमनिन्दया पात दृष्ट्यार्द्रया स भगवान् स्वकृतेन तुष्येत्। मैत्रेय उवाच क्षमाप्यैवं समीड्वांसं ब्रह्मणा च अनुमन्त्रितः कर्म सन्तानयामास सोपाध्याय ऋत्विगादिभिः वैष्णवं यज्ञसन्तत्ये त्रिकपालं द्विजोत्तमाः पुरोडाशं निरवपन् वीरसंसर्गशुद्धये अध्वर्युनाथः विषा यजमानो विशापते धिया विशुद्धया दध्यौ तथा प्रादुरभूदैः तदा स्वप्रभया तेषां द्योतयन्त्यादिशो दश मुष्टन्तेज उपानीतः तार्क्ष्येण स्तोत्रवाजिना श्यामो हिरण्यरशनोः अर्ककिरीटजुष्टो नीलालकभ्रमरमण्डितकुण्डलास्यः कंवब्ज चक्रशरचापगदासि जन्मव्यग्रैर्हिरण्मयभुजैरिव कर्णिकारः वक्षसि अधिश्रितवधूः वनमाल्युदारहास अवलोककलया रमयंश्च विश्वम् पार्श्वभ्रमध्यजनचामरराजहंसः श्वेतातपत्रशशिनोपरिरज्यमानः तमुपागतमालक्ष्य सर्वे सुरगणादयः प्रणेमुः सहसोताय ब्रह्मेन्द्रत्रक्षनायकाः तत्तेजसाहतरुचः सन्नजिह्वा ससाध्वसाः मूर्ध्ना धृताञ्जलिपुटा उपतस्तुः अधोक्षजम् अपि अर्वाक्वृत्तयो यस्य महित्वात्मभुवादयः यथामति गृह्णन्ति स्म कृतानुग्रहविग्रहं दक्षो गृहीतार्हणसाधनोत्तमं यज्ञेश्वरं विश्वसृजापरं गुरुं सुनन्दनन्दाद्यनुगैर्वृतं मुदा गृह्णन् प्रपेदे प्रयतकृताञ्जलिः दक्ष उवाच शुद्धं स्वदाम्युपरताखिलबुद्ध्यवस्थं चिन्मात्रमेकमभयं प्रतिषिध्य मायां तिष्ठन्त एव पुरुषत्वमुपेत्य तस्याम्
आस्ते पवानपरिशुद्ध इवात्मतन्त्रः ऋत्विज ऊचुः तत्त्वं न ते वयमनञ्जन रुद्रशापात् कर्मण्यवग्रहधियो भगवन् विदामः धर्मोपलक्षणमिदं त्रिविधध्वराख्यं ज्ञातं यदर्थमधिदैवमदो व्यवस्थाः सदस्या ऊचुः उत्पत्त्यध्वन्यशरण उरुक्लेश दुर्गेन्दकोग्र व्यालान्विष्टे विषयमृगतृष्यात्मगेहोरुभारः द्वन्द्वश्वभ्रेकलमृगभये शोकदावे अज्ञसार्थः पादौकस्ते शरणदकदा याति कामोपसृष्टः रुद्र उवाच तव वरदवराग्रौ आशिष इहाखिलार्थे ह्यपि मुनिभिरसक्तैः आदरेणार्हणीये यदि रचितधियं मा विद्यलोकोपविद्धं जपति न गणये तत्त्वत्परानुग्रहेण भृगुरुवाच यन्मायया गगनया प्रकृतात्मबोधा ब्रह्मादयस्तनुभृतस्तमसि स्वपन्तः नात्मन्सृतं तव विदन्ति अधुनापि तत्त्वं सोऽयं प्रसीदतु भवान् प्रणतात्मबन्धुः ब्रह्म उवाच नैतत्स्वरूपं भवतोऽसौ पदार्थभेदग्रहै पुरुषः यावदीक्षेत् ज्ञानस्य च अर्थस्य गुणस्य च आश्रयो मायामयाद्यतिरिक्तो यतस्त्वम् इन्द्र उवाच इदमप्यच्युत विश्वभावनं वपुरानन्दकरं मनोदृशा सुरविद्विक्षपणैरुदायुधैः भुजदण्डैरुपपन्नमष्टभिः पत्य ऊचुः यज्ञोऽयं तव यजनायकेन सृष्टः विध्वस्तः पशुपतिनाद्यदक्षकोपात् तं नस्त्वं शवशयनावशान्तमेदं यज्ञात्मनन्नलिनरुचा दृशा पुनीः ऋषय ऊचुः अनन्वितं ते भगवन् विचेष्टितं यदात्मनाचरसि हि कर्मणाज्यसे विभूतये यत उपसेदुरीश्वरी न मन्यते स्वयमनुवर्तति भवान् सिद्धा ऊचुः अयं त्वत्कथामृष्टपीयूषनद्या मनोवारणक्लेशदावाग्निदग्धः तृषार्तोऽवगाढो न सस्मारदावं न निष्क्रामति ब्रह्मसम्पन्नवन्नः यजमान्युवाच स्वागतं ते प्रसीद ईश तुभ्यं नमः श्रीनिवासस्त्रिया कान्तयात्रागिनः त्वामृते अधीशनागैर्मकः शोभते शीर्षहीनः कबन्धो यथा पूरुषः लोकपाला ऊचुः दृष्टः किं नो दृग्भिरसद्ग्रहैस्त्वं प्रत्यग्द्रष्टा दृश्यते येन दृश्यं माया ह्येषा भवदीया हि भूमन् यस्त्वं षष्ठः पञ्चबिल्भासि भूतैः योगेश्वरा ऊचुः प्रेयान्नतेऽन्योऽस्ति अमुतस्त्वयि प्रभो विश्वात्मनीक्षेत् न पृथक्य आत्मनः अतापि भक्त्येष तयोपधावताम् अनन्यवृत्त्या अनुगृहानवत्सल जगदुद्भवस्थितिलयेषु दैवतः बहुविद्यमानगुणयात्ममायया रचित आत्मवेदमतये स्वसंस्थया विनिवर्तितभ्रमगुणात्मने नमः ब्रह्म उवाच नमस्ते श्रितसत्त्वाय धर्मादीनां च सूतये निर्गुणाय च यत्काष्ठां नाहं वेदापरेऽपि च अग्निरुवाच यत्तेजसाहं सुसमिद्धतेजा हव्यं वहेषु अध्वर आज्यसिक्तं तं यज्ञिनं पञ्चविधं च पञ्चभिः स्विष्टं यजुर्भिप्रणतोऽस्मि यज्ञं देवा ऊचुः पुरा कल्पापाये स्वकृतमुदरीकृत्य विकृतं त्वमेव आद्यः तस्मिन् सलिल उरगेन्द्रादिशयने पुमान् शेषे सिद्धे हृदि विमृशित अध्यात्मपदविः स एव अध्याक्ष्णोः यः पतिचरसि वृत्यान् अवसिनः गन्धर्वा ऊचुः अंशांशास्ते देवमरीच्यादय एते ब्रह्मेन्द्राद्या देवगणा रुद्रपुरोगाः क्रीडाभाण्डं विश्वमिदं यस्य विभूमन् तस्मै नित्यं नाथ नमस्ते करवाम
विद्याधरा ऊचुः त्वन्माययार्थम् अभिपद्य कलेवरेऽस्मिन् कृत्वा ममाहमिति दुर्मतिः उत्पतैः स्वैः क्षिप्तोऽपि असद्विषयलालस आत्ममोहं युष्मत्कथामृतनिषेवक उद्युदस्येत् ब्राह्मणा ऊचुः त्वं क्रतुस्त्वम् अविस्त्वं हुताशस्वयं त्वं हि मन्त्रः समिद्दर्भपात्राणि च त्वं सदसृत्विजो दम्पती देवता अग्निहोत्रं स्वधा सोम आज्यं पशुः त्वं पुरागां रसाया महासूकरो दंश्रया पद्मिनी वारणेन्द्रो यथा स्तूयमानो नदल्लीलया योगिभिः युज्यहर्तत्रयी गात्रयज्ञक्रतुः सः प्रसीदत्वमस्माकमाकाङ्क्षतां दर्शनं ते परिभ्रष्टसत्कर्मणां कीर्त्यमाने नृभिर्नाम्नि यज्ञेशते यज्ञविघ्ना वयं यान्ति तस्मै नमः। मैत्रेय उवाच इति दक्षः कविर्यज्ञं भद्ररुद्रावमर्षितं कीर्त्यमाने हृषीकेशे सन्निन्ये यज्ञभावने भगवान् स्वेन भागेन सर्वात्मा सर्वभागभुक् दक्षं भभाष आभाष्य प्रीयमान इव अनघ। श्रीभगवानुवाच अहं ब्रह्मा च सर्वश्च जगतः कारणं परम् आत्म ईश्वर उपद्रष्टा स्वयं दृक् अविशेषणः आत्ममायां समाविश्य सोऽहं गुणमयीं द्विज सृजन् रक्षन् हरन् विश्वं दध्रे संख्यां क्रियोचितां तस्मिन् ब्रह्मणि अद्वितीये केवले परमात्मनि ब्रह्मरुद्रौ च भूतानि वेदेन अज्ञो अनुपश्यति यथा पुमानस्वाङ्गेषु शिरः पाण्यादिषु क्वचित् पारक्य बुद्धिं कुरुते एवं भूतेषु मत्परः त्रयाणामेकभावानां यो न पश्यति वैभिदां सर्वभूतात्मनां ब्रह्मन् स शान्तिम् अधिगच्छति। मैत्रेय उवाच एवं भगवतादिष्टः प्रजापतिपतिर्हरिम् अर्चित्वा क्रतुना स्वेन देवान् उभयतो अयजत् रुद्रं च स्वेन भागेन ह्युपादावत् समाहितः कर्मणा उदवसानेन सोमपानितरानपि उदवस्य सह ऋत्विग्भिः सस्रौ अवभृतं ततः तस्मा अपि अनुभावेन स्वेनैव अवाप्तराधसे धर्म एव मतिं दत्त्वा त्रिदशास्ते दिवं ययुः एवं दाक्षायणीयित्वा सती पूर्वकलेवरं यज्ञे हिमवतक्षेत्रे मेनायामिति सुश्रुम तमेव दयितं भूय आवृन्ते पतिमम्बिका अनन्यभाव एकगतिं शक्तिः सुप्तेव पूरुषम् एतद्भगवतः शम्भो कर्म दक्ष अध्वरदृगः श्रुतं भागवतात् शिष्यात् उद्धवान्मे बृहस्पतेः इदं पवित्रं परमीशचेष्टितं यशस्यम् आयुष्यम् अगौगमर्शनं यो नित्यदा कर्ण्यनरोऽनुकीर्तयेत् धुनोत्यगं कौरवभक्तिभावतः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे दक्षयज्ञसन्धानय नाम सप्तमोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।